तंत्रयुक्तिः प्राचीना भारतीय शोधाभिव्यक्ति पद्धतिः। त्रयः विभागाः विषयनिरूपणस्य। तृतीये विभागे स्मः तंत्रयुक्ति अवगाहनं सोदाहरणम् इति। अत्र तावत् याः 32 तंत्रयुक्तयः आचार्येण कौटिल्येन प्रस्तुताः तेषां त्रयः विभागाः कृताः। विषयनिर्माणाय 11, ग्रंथप्रबन्धनाय 12 युक्तयः, भाषापरिष्काराय 9 युक्तयः इति। तत्र तावत् इदानीं ग्रंथप्रबन्धनाय स्ट्रक्चरिंग अ ट्रीटाइस् तत्र 4 युक्तयः एतावता दृष्टाः। अधिकरणं योगः, उद्देशः, निर्देशः इति। तत्र 4 युक्तयः दृष्टाः एतावता, सोदाहरणञ्च निरूपिताः। अधिकरणं विधानम्, उद्देशः निर्देशः इति। अधुना पूर्वपक्षः उत्तरपक्षः इति युक्तियुगं वयं पश्यामः। प्रतिषेद्धव्यं वाक्यं पूर्वपक्षः इति आचार्यः कौटिल्यः तस्य निर्वचनं ददाति। यद् वाक्यं निराकरणीयं, वाक्यम् इत्यत्र केवलं वाक्यमित्येव न अवगन्तव्यं। वाक्यम् इत्युक्ते वाक्यसूचितः विचारः इति। तर्हि प्रतिषेद्धव्यः विचारः पूर्वपक्षः इत्युच्यते इति अर्थः गम्यते। अस्य च उदाहरणं स्वयम् आचार्येण कौटिल्येन दीयते। तत्र पूर्वपक्षः अयं प्रस्तूयते। स्वाम्यमात्यव्यसनयोः अमात्यव्यसनं गरीयः इति एकं वाक्यमस्ति। 8मे अधिकरणे 1मे अध्याये इति भरद्वाजः कथयति। तत्र स्वामी राजा अस्ति, अमात्यः तन्नाम मन्त्री अस्ति। द्वयोः मध्ये कस्य व्यसनं, कस्य समस्या, कस्य पीडा तत्र गरीयसी, कस्य द्वयोः अपि तत्र पीडायाम् उत्पन्नायां कस्य पीडा प्रथमं निवारणीया इति प्रश्ने सति भरद्वाजः अभिप्रैति यत् अमात्यव्यसनं गरीयः इति। अयं च पूर्वपक्षः। स्वामिनः व्यसनं, राज्ञः व्यसनं महत् इति न, अपि तु अमात्यस्य व्यसनमेव गरीयः इति पूर्वपक्षः। तत्र भरद्वाजः अपि तत्र कारणानि वदति। पूर्वपक्षः अपि केवलेन प्रतिज्ञावचनेन न साध्यते। तत्र स्वयं कथयति सः, मंत्रफलावाप्तिः, कर्मानुष्ठानम्, आयव्ययकर्म, दण्डप्रणयनम्, अमित्र अटवीप्रदे प्रतिषेधः, राज्यरक्षणं, व्यसनप्रतीकारः, कुमाररक्षणम्, अभिषेकश्च कुमाराणाम् आयत्तम् अमात्येषु इति। तत्रापि प्रबलं कारणमस्ति। नाना कार्याणि सन्ति अमात्यस्य। मन्त्रः नाम अत्यन्तं मुख्यसूचनाः दातव्याः राज्ञे। यदाधारेण राजा कार्यं करोति, मंत्रफल अवाप्तिः, कर्मानुष्ठानं, नानाविधानि राज्यसम्बद्धानि कर्माणि तानि कर्तव्यानि। तत्रापि विशिष्य आयव्ययकर्म, एकोनामिक एक्टिविटीज़, दण्डप्रणयनं, राजा दण्डं ददाति, दण्डस्य निर्वहणं करणीयं खलु। यः अपराधी तस्मै दण्डप्रापणं करणीयम्। अमित्र अटवी प्रतिषेधः, अमित्राणां निवारणं करणीयम्। अटवी इत्यादि वनादि प्रदेशस्यापि निग्रहः करणीयः। नगरस्य परिरक्षणं करणीयं। राज्यरक्षणं, व्यसनप्रतीकारः, राजकुमाराणां रक्षणं, तेषाम् अभिषेकः इत्येवं तेषां च अध्ययनम् इत्येतत् सर्वम् आयत्तम् अमात्येषु। तस्मात् स्वामिनः अमात्यस्य च युगपत्
व्यसने आयाते तर्हि अमात्यस्य व्यसनं प्रथमं परिहरणीयम् इति भरद्वाजस्य यद् मतं तत् सूचितम् आचार्यकौटिल्येन। अग्रे उच्यते अमात्यव्यसनं गरीयः इति पूर्वपक्षः, किन्तु स्वामिव्यसनमेव गरीयः इति सिद्धान्तः अग्रे निरूप्यते। परन्तु अत्र भवन्तः द्रष्टुमर्हन्ति कथम् आचार्यः कौटिल्यः पूर्वपक्षस्यापि सम्यक् निरूपणं चकार इति। अत्र विस्तरेण कियत् कार्यमस्ति मन्त्रिणः, तर्हि अमात्यः मन्त्री यः अस्ति तस्य एतावन्ति कार्याणि सन्ति, यदि एतानि कार्याणि नष्टानि न स्युः, नाम राज्यपालने एतेषां मुख्यं स्थानमस्ति, तस्मात् कारणात् मन्त्रिणि व्यसनपतिते तर्हि एतानि कार्याणि नष्टानि भवन्ति, तस्मात् अमात्यव्यसनं गरीयः इति तत्र पूर्वपक्षस्यापि सहेतुकं निरूपणम् आचार्यः कौटिल्यः प्रदर्शयति। एवमेव ग्रन्थरचनसन्दर्भे स्वयं ग्रन्थकृत् शोधकर्ता स्वसिद्धान्तं प्रतिपादयेत्, परन्तु तत्र के पूर्वपक्षाः सम्भाविताः तेषां सर्वेषामपि सम्यक् निरूपणं कुर्यात् सः शोधकृत्। मम मनसि कश्चन सिद्धान्तः आगतः, तत् प्रतिपादयितुं यत्किञ्चित् दुर्बलं पूर्वपक्षवचनम् अहं स्थापयामि इति चेत् कदाचित् कार्यं समाप्येत, किन्तु कालान्तरे तस्य विचारस्य स्थिरता न भवति। यदि कश्चन विचारः सिद्धान्तः स्थिरं तिष्ठेत्, प्रबलानां पूर्वपक्षाणाम् उपन्यासः करणीयः, तेषां निरासः करणीयः, येन दीर्घकालं यावत् स च सिद्धान्तः तिष्ठति। तस्मात् पूर्वपक्षस्यापि जागरूकतया प्रणयनं करणीयम् इति अत्र ज्ञायते। द्वितीयमेकम् उदाहरणं पश्यामः पूर्वपक्षस्य, तत् चरकसंहितातः तदुदाहरणं भवति। न मत्स्यान् पयसा सह अभ्यवहरेत् इति आत्रेयवचनम्, इदं सिद्धान्तवचनं, परन्तु पूर्वपक्षवचनम् एवमस्ति, सर्वान् एव मत्स्यान् पयसा अभ्यवहरेत् अन्यत्र चिलिचिमात् इति भद्रकाप्यवचनम् इति वयं पश्यामः। तत्र आत्रेयः ऋषिः वदति पयसा सह क्षीरेण सह मत्स्यभक्षणं विरुद्धाहारः भवति, आरोग्ये तत्र हानिं जनयति इति सिद्धान्तः। परन्तु तत्रापि पूर्वपक्षः तत्र प्रतिष्ठापितः, सर्वान् एव मत्स्यान् पयसा सह अभ्यवहरेत्। तत्र कोऽपि दोषः नास्ति, मत्स्यानां क्षीरेण सह भक्षणे कोऽपि क्लेशः न भवति। चिलिचिमः इति कश्चन मीनविशेषः, मत्स्यविशेषः अस्ति, स एव केवलं पयसा सह न अभ्यवहरणीयः, न खादनीयः, परन्तु एतद्विहाय अन्ये सर्वेपि मत्स्याः पयसा सह भोक्तुं शक्याः इति यद् भद्रकाप्यवचनमस्ति, तद्वचनं पूर्वपक्षरूपेण तत्र उपन्यस्तमस्ति। इत्येवं सर्वेषु शास्त्रेषु पश्यन्तु, आयुर्वेदः इति चेत् का भावना सामान्यतः, तत्र रोगः रोगस्य भैषज्यं तावदुक्तं भवति इति न, तत्रापि पूर्वपक्षसिद्धान्तादिव्यवस्था आसीत्। अतः तदपि शास्त्रत्वेनैव आसीत्। अतः तत्रापि पूर्वपक्ष सर्वेष्वपि शास्त्रेषु, सर्वेषु अपि आधुनिकेषु प्राचीनेषु सर्वेष्वपि शास्त्रेषु पूर्वपक्षस्य सिद्धान्तस्य च प्रयोगः अवश्यं कर्तुं शक्यः। तत्रापि कथं पूर्वपक्षाणां प्रदर्शनं कृतमस्ति इति उदाहरणद्वयम् अस्माकं वेदान्तग्रन्थेषु, अन्येष्वपि ग्रन्थेषु, तर्कग्रन्थेषु, न्यायशास्त्रग्रन्थेषु, सर्वत्रापि योगशास्त्रग्रन्थेषु सर्वत्रापि वयं पूर्वपक्षसिद्धान्तविचारं द्रष्टुं शक्नुमः। तस्मात् सिद्धान्तः किमाधारितः इति चेत् प्रबलपूर्वपक्षस्य उपस्थापनं तन्निराकरणं तदाधारितः। तस्मात् समीचीनानां पूर्वपक्षाणाम् उपन्यासः सम्यक्तया च तत्र उपस्थापनीयः इति, तत् कार्यं सम्यक् कर्तव्यम् इति एषा तन्त्रयुक्तिः
बोधयति। तत्रापि वयं शास्त्राणाम् अवलोकनं कुर्मः चेत् प्रबलस्य पूर्वपक्षस्य तदपेक्षया दुर्बलस्य इत्येवं पूर्वपक्षे अपि काचित् व्यवस्था कर्तुं शक्या। अन्यदपि एकस्य सिद्धान्तस्य एक एव पूर्वपक्षः इति न, एकस्य विचारस्य नैके पूर्वपक्षाः भवितुमर्हन्ति। यावदधिकं पूर्वपक्षस्थापनं तस्य च खण्डनं तावदधिकं सिद्धान्तदार्ढ्यं भवति। तस्मात् कारणात् कदापि तत्र विचारविरोधो जातः इति पलायनं न आसीत् प्राचीनभारतीयशास्त्रज्ञानं। ते विचारविरोधमेव कामयन्ते स्म, येन प्रबलप्रतीकारः कर्तुं शक्यः इति। तस्मात् एषा एका विशिष्टा युक्तिः भारतीयशास्त्रेषु अत्यन्तं सम्यक् उपयुक्ता इति। अतः अनुसन्धाता इदं फलितं भवति। अनुसन्धाता सम्भाव्यपूर्वपक्षान् सर्वान् यावत् शक्यं संगृह्य तत्र उपस्थापयेत्। किञ्च पूर्वपक्षस्यापि प्रस्तुतीकरणं सम्यक् समग्रप्रस्तुतीकरणं कर्तव्यं। पूर्वपक्षः एव खलु इति कारणेन तत्र अजागरूकता न भवेत्। पूर्वपक्षस्यापि सम्यक् प्रस्तुतीकरणं करणीयम्। अस्माकं भाष्यग्रन्थान् वयं यदा पश्यामः पूर्वपक्षाणामपि बहु समग्रतया प्रस्तुतीकरणं वयं द्रष्टुं शक्नुमः। अतः तत्र अपूर्णप्रस्तुतीकरणादिकं निवारणीयं भवति। अनन्तरम् अन्यत् पूर्वपक्षं पूर्वपक्षार्थमेव न स्थाप्यते, पूर्वपक्षः पूर्वपक्षार्थमेव न स्थाप्यते, प्रबल उत्तरं दातुं सामर्थ्यमपि तत्र आवश्यकं, येन च सिद्धान्तः दृढः भवति, तात्विक आधारभूमिः अपि सम्यक् प्रतिष्ठापिता भवति। परीक्षकः अपि पश्येत् कियता आत्मविश्वासेन कश्चित् शोधकर्ता पूर्वपक्षाणाम् उपस्थापनं करोति, पूर्वपक्षाणां च समग्रं प्रस्तुतीकरणं क्रियते वा, स्वसौकर्यानुसारं प्रस्तुतीकरणं करोति वा इत्यादि अपि सः परीक्षकः निरीक्षितुं शक्नोति। अग्रिमां तन्त्रयुक्तिं पश्यामः, उत्तरपक्षः इति। अन्येषु ग्रन्थेषु अयमेव उत्तरपक्षः निर्णयः, प्रत्युत्सारः इत्यादि नामधेयेनापि तत्र इयं युक्तिः ज्ञायते। अतः उत्तरपक्षः, निर्णयः, प्रत्युत्सारः इति समाना एव युक्तिः। कौटिल्यः आचार्यः अत्र उत्तरपक्षः इत्येव नामधेयं स्वग्रन्थे उपयुङ्क्ते। तस्य च उत्तरपक्षस्य इदं निर्वचनं, तस्य निर्णयवाक्यम् उत्तरपक्षः इति। पूर्वपक्षस्य लक्षणम् एवमासीत्, प्रतिषेद्धव्यं वाक्यं पूर्वपक्षः, उत्तरपक्षो नाम तस्य निर्णयवाक्यम् उत्तरपक्षः इति। नाम प्रतिषेद्धव्यस्य वाक्यस्य विषये यत् निर्णयवाक्यं प्रयुज्यते, कथं सः प्रतिषेधः कर्तव्यः इति निर्णयः यः प्रदर्श्यते तत् उत्तरपक्षनाम्ना अभिधीयते। विचारितस्य अर्थस्य व्यवस्थापनम् इत्यपि श्रूयते। तत्र इदानीं वयम् उदाहरणं पश्यामः। स्वयम् आचार्यः कौटिल्यः उदाहरणं प्रदर्शयति। स्वां यमात्य जनपददुर्गकोशादिव्यसनेषु पूर्वं गरीयः नेति भरद्वाजः तन्निराकरोति कौटिल्यः, तदा यत्तत्त्वात् कूटस्थानीयः हि स्वामी इति। तत्र किमस्ति इति चेत् स्वामी, अमात्यः, जनपदं, दुर्गः, कोशः इत्यादि सप्ताङ्गानि यानि सन्ति तेषु पूर्वं गरीयः, पूर्वस्य राज्याङ्गस्य व्यसनं गरीयः इति उच्यते। नाम कोशस्य व्यसनमस्ति, ततः पूर्वं दुर्गमस्ति। कोशस्य दुर्गस्य च उभयोः युगपद्व्यसनम् आयाति चेत् कोशापेक्षया दुर्गव्यसनस्य निवारणे यत्नः करणीयः। दुर्गात् पूर्वं जनपदः अस्ति, जनपदस्य दुर्गस्य च युगपद्व्यसनम् आयाति चेत्
जनपदव्यसनस्य निवारणं प्रथमं करणीयम्। एवमेव तत्र स्वामी अस्ति, अनन्तरम् अमात्यः अस्ति। तस्मात् अमात्यस्वामिनोः युगपद्व्यसनप्राप्तौ कस्य व्यसनस्य निवारणं प्रथमं करणीयं? स्वामिनः व्यसनस्य निवारणं प्रथमं कर्तव्यम् इति विचारः। पूर्वं व्यसनेषु गरीयः इति। परन्तु भरद्वाजः कथयति अमात्यव्यसनमेव गरीयः इति पूर्वपक्षं। तत्र तस्य उत्तरं सिद्धान्तं कल्पयति, रचयति आचार्यः कौटिल्यः। तदा यत्तत्वात् सर्वमपि अन्यानि सर्वाण्यपि अङ्गानि राज्यांगानि यानि सन्ति, अमात्य, जनपद, दुर्ग, कोशादि सर्वमपि तत्र स्वाम्यायत्तत्वात्, स्वामी अस्ति चेत् इदं सर्वं भवति। स्वामिनः एव क्लेशः चेत्, मूले कुठारः चेत् सर्वं नश्यति। कूटस्थानीयः हि स्वामी, स्वामी कूटवत् तत्र मध्ये स्थितः। तस्य कूटस्थानीयः यः स्वामी, मूलस्थानीयः यः स्वामी, तस्यैव आधारशिलाभूतस्य स्वामिनः एव यदि व्यसनं, तर्हि अन्येषामपि व्यसनाधिक्यम् एतावता न स्थगयति। पुनः विवरणमपि कौटिल्य अर्थशास्त्रे कथितमस्ति। तस्य सरलवाक्येन तत्र संस्कृते तत्र वाक्यसङ्ग्रहः दत्तः आचार्यः कौटिल्यः। इदमपि अभिप्रैति यत् राजा एव मन्त्रिणां, पुरोहितानाम्, अन्येषां सेवकानां, विविधविभागाध्यक्षाणां च नियुक्तिव्यवहारं करोति खलु। तस्मात् कारणात् राजा मूलभूतः। राजा अस्ति चेत् मन्त्रिणां, पुरोहितानाम्, अन्येषां सेवकानां, विभागाध्यक्षाणां नियुक्तिर्भवति। राजा एव नष्टः चेत् इदं तत्र क्लेशाय, प्रजाजनानां, राज्यस्य च उपद्रवाणां परिहारं राजा एव करोति। उन्नतिपराणाम् उपायानां निर्वहणं सः एव करोति। मन्त्रिणः अपि यदा आपत् भवति तदा सः मन्त्री कदाचित् नष्टश्चेदपि अपरस्य नियोजनं कार्यं कर्तुं शक्नोति राजा, तेन कार्यमपि साधयितुं शक्नोति राजा। तस्मात् कारणात् स्वाम्यमात्यव्यसनयोः मध्ये तत्र स्वामिव्यसनमेव गरीयः, तस्यैव परिहारः प्रथमम् अन्वेष्टव्यः इति कश्चन लघुः सिद्धान्तः, उत्तरपक्षः। तत्रापि भवन्तः पश्यन्ति तत्र सम्यक् सहेतुकं निरूपणम् उत्तरपक्षस्य कृतमस्ति इति द्रष्टुं शक्यते। तस्मात् अनुसन्धाता इदं भावयेत्, ओ पूर्वपक्षः प्रस्तुतः न इति कथनेन पूर्वपक्षः न निर्गच्छति। सङ्कल्पमात्रेण आम् अयं पूर्वपक्षः न स्वीक्रियते इति उच्यते चेत् पूर्वपक्षः न गच्छति। सिद्धान्तं दृढीकर्तुं भूयसा प्रयत्नेन युक्तियुक्ततया सप्रमाणं पूर्वपक्षाणां निराकरणं कर्तव्यं। केवलेन तत्र नकारप्रयोगेण, नयः प्रयोगेण पूर्वपक्षः न गच्छति। तत्रैव हेतूनां प्रमाणानाम् उपन्यासः कर्तव्यः। अन्यत् शोधकर्ता किं कुर्यात् इति चेत्, यदा पूर्वपक्षः लभ्यते स एव मम अवसरः इति सः स्वीकुर्यात्। स्वसामर्थ्यं, स्वबौद्धिकवैदग्ध्यं तत्र सः पूर्णतया प्रदर्शयेत्। ओ इदं किमर्थम् आगतम् इति व्यसनं न अनुभवेत्, कष्टं, शङ्कां वा पीडां वा न अनुभवेत्। इतोपि अधिक पूर्वपक्षाः भवन्तु, अहं तेषां निराकरणं करोमि इति स्वसामर्थ्यस्य, बुद्धिवैषद्यस्य प्रदर्शनार्थं पूर्वपक्षम् अवसरत्वेन विभाव्य सः अग्रे प्रवर्तेत, येन शोधकर्तुः अपि वैदग्ध्यं ज्ञायते, ग्रन्थस्यापि यः सिद्धान्तः सः अपि दृढभूमौ तिष्ठति इति, तेन च शास्त्रीयप्रौढता तत्र प्रकाशते। तस्मात् अवश्यमेव उत्तरपक्षस्य यथोचित उपन्यासः, प्रयोगः करणीयः शोधकर्त्रा। परीक्षकः अपि इदं पश्येत्, सिद्धान्तस्य प्रभावशालितया कथं समग्रतया च निरूपणं कृतम् इति सः परीक्षकः द्रष्टुं शक्नुयात्। अनेन मूल्याङ्कनमपि सम्यक् कर्तुं शक्यते। यदि तत् सम्यक् अस्ति तर्हि शोधकार्यस्य, शोधनिष्पत्तेः, शोधफलस्य च सुदृढता
भवति। अनुसन्धातुः च कौशलम् उत्तरपक्ष अभिव्यक्तिः कथं जाता अस्ति इत्यनेन परीक्षकः सम्यक् मापयितुं शक्नोति इति पूर्वपक्ष उत्तरपक्षौ अस्माकं शास्त्रस्य मूलभूतौ भारतीयपरम्परायाः एव अत्यन्तं विशिष्टांशौ इति वक्तुम्। एवञ्च पूर्वपक्षः उत्तरपक्षः इत्येतद् युक्तिद्वयं भारतीयशास्त्रपरम्परायाः यदाधारभूतं ग्रन्थरचना पद्धतौ अपि तस्य मुख्यं स्थानं दत्तमस्ति, तन्त्रयुक्ति अन्तर्गतता अपि तस्य अस्ति इति वयम् अत्र अवलोकयितुं शक्नुमः। अतः शोधकर्ता अवश्यमेव एतद् युक्तिद्वयं सम्यक् प्रयुञ्जीत स्वस्मिन् ग्रन्थे। इदानीम् अग्रिमयुक्तियुगलं पश्यामः। अतिक्रान्तावेक्षणम् अनागतावेक्षणम् इति। तत्र पूर्वपक्ष उत्तरपक्षयोः विषये बहु प्रसिद्धिः अस्ति। अतिक्रान्तावेक्षण अनागतावेक्षणयोः अपि बहु प्रयोगः अस्ति शास्त्रेषु, किन्तु शास्त्रकारेण अतिक्रान्तावेक्षणयुक्तेः प्रयोगः कृतः अस्ति इति तस्य ज्ञानं न जायते, परन्तु प्रयोगस्तु वर्तते एव। अस्य च अग्रिमस्य तत्र युक्तिविशेषस्य च प्रयोगः अस्त्येव। तत् पश्यामः। इदानीं ग्रन्थस्य संरचना अर्थं तस्य अत्यन्तमेव उपयोगः भवति। तस्य निर्वचनं कौटिल्याधारेण एवम् अस्ति। पुरस्ताद् एवम् उक्तम् इति अतिक्रान्तावेक्षणम् इति लक्षणम्। अस्य उदाहरणमस्ति अमात्यसम्पदुक्ता पुरस्तात् इति उदाहरणं। प्रथमं किञ्चित् लक्षणस्य विषये एव पश्यामः। ग्रन्थः विशालः भवति, नाना अध्यायवान् भवति। शोधकार्ये अपि शोधप्रबन्धे अपि भवन्तः नाना अध्यायेषु विचारं प्रस्तुवन्ति। तत्र कदाचित् कस्यचन विषयस्य पुनरुक्तिसन्दर्भः, पुनः प्रपञ्चसन्दर्भः, पुनर्विवरणसन्दर्भः यदा आयाति, पूर्वमेव विवृतस्य अर्थस्य पुनर्विवरणं न कर्तव्यं। पूर्वत्र दृश्यताम् इति अतिक्रान्तस्य अवेक्षणम्। अत्र विवरणं प्रसक्तं चेदपि पूर्वत्रैव तस्य विवृतत्वात् पूर्वत्र दृश्यताम् इति सूचनम् अतिक्रान्तावेक्षणं भवति। अयं पदार्थः लक्षणमपि इदमेव भवति। तत्र षष्ठे अधिकरणे प्रथमे अध्याये कौटिल्यार्थशास्त्रे प्रकृतिसम्पदः इति विचारः अस्ति। तत्र स्वामी, अमात्यः, दुर्गः, कोशः इत्यादि, अनन्तरं प्रजाः इत्येवम् अस्ति खलु। तत्र एकैकस्य निर्वचनं जायमानमस्ति। षष्ठे अधिकरणे यदा अमात्यस्य विषये, अमात्यरूपप्रकृतेः विषये तत्र विवरणं प्रसक्तं, तदा उच्यते आचार्येण कौटिल्येन अमात्यसम्पत् उक्ता पुरस्तात् इति। पूर्वत्र एव, तन्नाम प्रथमे अधिकरणे एव नवमे अध्याये तत्र कश्चन सन्दर्भः आयातः। राज्ञः अत्यन्तं निकटवर्ती अमात्यः भवति। अतः राज्ञः ये सद्गुणाः भवन्ति, राजा कथं स्वात्मानं सज्जीकुर्यात् इत्यादि सन्दर्भे तत्र अमात्यस्यापि विवरणं तत्रैव कृतं। तत्प्रसङ्गेन तत्रैव अमात्यसम्पत्, अमात्यस्य गुणविशेषाः तत्रैव कथिताः, नाम प्रथमाधिकरणे कथिताः। षष्ठे अधिकरणे पुनः तस्य कथनस्य सन्दर्भे आगते सति पुनः पूर्वोक्तविचाराणां कथनं न क्रियते। तत्र दृश्यतां
पूर्वत्र अतिक्रान्तविभागः वीक्ष्यताम् इति उच्यते। तत्र पूर्वत्र किं कथितमस्ति? अमात्यः कीदृशः भवेदिति। प्रथमाधिकरणे जानपदः, अभिजातः, स्ववग्रहः, कृतशिल्पः, चक्षुष्मान्, प्राज्ञः, धारयिष्णुः, दक्षः, वाग्मी, प्रगल्भः, प्रतिपत्तिमान्, उत्साहयुक्तः, प्रभावयुक्तः, क्लेशसहः इत्येवं महती अमात्य संपत् पूर्वमेव विवृता अस्ति। तस्य अयं विषयः अत्रापि उक्तः इति विभाव्यताम् इति। नाम आधुनिकपरिभाषायां हैपर् लिङ्क् इति वयं वदामः। नाम पूर्वत्र अन्यत्र यः कश्चन विषयः द्रष्टव्यः चेत् तस्य अत्र तत्र केवलं लिङ्क् दीयते, तस्य नोदनेन तत्र गच्छति। एवमेव इदं हैपर् लिङ्किङ्ग् प्रिन्सिपल् तत्र अतिक्रान्तावेक्षणेन अस्माभिः ज्ञातुं शक्यते। इदम् उदाहरणं तत् स्फुटयति। एवम् आयुर्वेदशास्त्रे अपि तस्य उदाहरणं द्रष्टुं शक्नुमः। तत्र चिकित्सास्थानं भवति, षष्ठं स्थानं, तत्र सूत्रस्थानम् इत्यादि स्थानानि, यथा कौटिल्य अर्थशास्त्रे अधिकरणानि महाप्रविभागाः भवन्ति, एवम् अत्र चिकित्सास्थानं, सूत्रस्थानम् इत्यादि स्थानानि तत्र महान्ति भवन्ति। चिकित्सास्थानं षष्ठं स्थानं भवति। तत्र षष्ठम् अधिकरणम् इति वक्तुं शक्नुमः। तत्र इदं वाक्यं दृश्यते, त्रयोदशविधः स्वेदः स्वेदाध्याये निदर्शितः मात्रा कालविदा युक्तः स च शीतज्वरापहः इति। तत्र चिकित्सास्थाने षष्ठे अधिकरणे किं ज्वरचिकित्सा उच्यते, नानाविधज्वरचिकित्साः उच्यन्ते। तत्र स्वेदनम् इत्यपि काचित् ज्वरचिकित्सा। किम् उच्यते इति चेत् स्वेदनप्रक्रिया पूर्वत्रैव विवृता, स्वेदाध्याये विवृता। वयं षष्ठे अधिकरणे स्मः, षष्ठे चिकित्सास्थाने स्मः, किन्तु प्रसङ्गान्तरवशात् सूत्रस्थाने एव स्वेदनप्रकाराः उक्ताः। संकरः, प्रस्तरो, नाडी, परिषेको, वगाहनम् इत्येते स्वेदयन्ति त्रयोदश इति महान् श्लोकः अस्ति। तत्र सूत्रस्थाने चतुर्दशे अधिकरणे, चतुर्दशे अध्याये, नाम प्रथमं भवति सूत्रस्थानं, प्रथमम् अधिकरणं भवति सूत्रस्थानं, तत्रैव त्रयोदशविधस्वेदः कथितः। तस्मात् षष्ठे ज्वरचिकित्सासन्दर्भे पूर्वं प्रपञ्चितस्य स्वेदनप्रकारस्य त्रयोदशविधस्य पुनः प्रपञ्चः न क्रियते, पूर्वत्र दृश्यताम् इति सूच्यते। इदम् अतिक्रान्तावेक्षणं तत् राजकीयग्रन्थे, तन्नाम अर्थशास्त्रे, तत्र आयुर्वेदशास्त्रे अपि तत्र उपयुज्यते इति उदाहरणद्वयं। यस्मिन् कस्मिन्नपि शास्त्रे अपि नाम महदाकारवत् यत् शास्त्रं, नाना अधिकरणयुक्तं यत् शास्त्रं, तत्र सर्वत्रापि तत्र इयं युक्तिः अवश्यमेव सम्यक् प्रयोक्तुं शक्या। नाम अग्रिमां युक्तिमपि दृष्ट्वा अनेन किं फलितम् इति पश्यामः शोधकर्तुः परीक्षकस्य च। अनागतावेक्षणस्यापि साजात्यमस्ति, अतिक्रान्तावेक्षणसाजात्यमस्ति। अतः द्वयोः अपि फलितांशः समानः एव भवति। अनागतावेक्षणं पश्यामः। पश्चादेवं विहितम् इति अनागतावेक्षणम् इति निर्वचनं दत्तमस्ति आचार्येण कौटिल्येन। तत्र किमस्ति इति चेत् पूर्वम् अतिक्रान्तावेक्षणस्य लक्षणं स्मर्तव्यं पुरस्तादेवं विहितम् इति। अत्र तु पश्चादेवं विहितम् इति अनागतावेक्षणं। नाम अधुना कश्चन विचारः प्रसक्तः, किन्तु सः इतोपि अत्यन्तम् औचित्येन आगामिनि प्रकरणान्तरे तत्र निरूप्यते। तर्हि अत्र तस्य विवरणं न कुर्मः, अग्रे दृश्यताम् इति। पूर्वतनस्य तु अत्र विवरणं न क्रियते, यतोहि पूर्वमेव तस्य विवरणस्य कृतत्वात् इति अतिक्रान्तावेक्षणं पूर्वत्र दृश्यताम् इति।
अनागतावेक्षणं नाम एतत् स्थानापेक्षया आगामिनि स्थाने अस्य विवरणम् इतोपि समीचीनतरं युक्ततरञ्च भवति, अतः तत्र दृश्यतामिति अग्रिमग्रन्थभागं प्रति प्रदर्शनं, तत् अनागतावेक्षणम्। अनागतः योऽयं ग्रन्थभागः नाम अग्रे वर्तते तत्र दृश्यतां, तस्य अवेक्षणं क्रियताम् इति अनागतावेक्षणम् इति। उदाहरणमपि तत्रैव प्रयुक्तमस्ति आचार्येण कौटिल्येन। तुलाप्रतिमानं पौतवाध्यक्षे वक्ष्यामः इति। तत्र तुलाप्रतिमानं नाम तुला नानाविध वस्तूनां तोलनं करणीयं, तस्य वेट् एण्ड् मेजर्स्, तत्र किलोग्राम् ग्राम् इत्यादि भवति, अनन्तरं तस्य तुलना कथं करणीया इत्यादि तस्य विषयः वक्तव्यः अस्ति। स च विषयः पौतवाध्यक्षः इति, पौतवाध्यक्षम् इति कश्चन अधिकरण अध्यायविशेषः भवति, तत्र उच्यते अस्माभिः, अधुना नोच्यते। नाम इदानीं तावत् स्वर्णाध्यक्षः यः अस्ति, सूपरिण्टेण्डेण्ट् आफ् गोल्ड् इन् गोल्ड् स्मित्स् आफीस्, नाम स्वर्णाध्यक्षः स्वर्णकारः स्वर्णविचाराणां निर्वहणं यः करोति राज्ये, तस्य विषये उच्यमानमस्ति द्वितीयाधिकरणे 13 इदं वाक्यं। तत्र तुलाप्रतिमानं पौतवाध्यक्षे वक्ष्यामः इति। तर्हि पौतवाध्यक्ष अध्यायः कुत्र अस्ति? इदानीं 13 अध्यायः द्वितीयाधिकरणस्य पौतवाध्यक्षस्य अध्यायः। पौतवाध्यक्षो नाम यः वेट्स् एण्ड् मेजर्स् तद्विषये सः निर्वहणं करोति, सः मेजर्मेण्ट् इत्यादि यः स्टाण्डर्डैस् करोति, किलोग्राम् इत्यादि, सः पौतवाध्यक्षः इत्युच्यते। तद्विषयकः अध्यायः 19 अध्यायः भवति। इदानीं वयं 13 अध्याये स्मः। अस्य तुलाप्रतिमानविचारस्य प्रपञ्चः भवद्भिः 19 अध्याये, अस्मिन्नेव अधिकरणे अग्रे 19 अध्याये दृश्यताम् इति तुलाप्रतिमानं व्याख्यातम् इत्यपि वाक्यं द्रष्टुं शक्नुमः। तुलाप्रतिमानस्य व्याख्यानं 19 अध्याये यत् कृतं तस्य पूर्वमेव तत्र सूचना अस्ति 13 अध्याये पश्चादेवं विहितम् इति। तत्र भविष्यत्काललकारप्रयोगेण वक्ष्यामः इति। पूर्वत्र तावत् स्वेदाध्याये निदर्शितः इति भूतकालप्रत्यययुक्ततया प्रयोगः, अत्र वक्ष्यामः इति भविष्यत्कालस्वरूपं प्रदर्शितम्। एवं पुरस्तात् पश्चात् उक्तानां विचाराणां प्रसक्ते सन्दर्भे अपुनरुक्तिः, तत् अनागतावेक्षण अतिक्रान्तावेक्षणतन्त्रयुक्त्योः कार्यं भवति। अनेन किं जायते इति बहु प्रयोजनं तस्य अस्ति। नाम अनेन ग्रन्थगरिमा, तन्नाम ग्रन्थस्य भारवत्वं न्यूनीक्रियते, नाम उक्तस्यैव पुनरुक्तिः निवार्यते इत्यपि वयं ज्ञातुं शक्नुमः। इत्येवं तत्र बहुविधानि उदाहरणानि इतोपि अपि सन्ति। एतस्य सर्वेषु ग्रन्थेषु स्वयमपि अन्वेष्टुं शक्नुमः। तद् एक क्रियारूपेण ये शास्त्रं पठन्ति, संस्कृतं पठन्ति, प्राचीनग्रन्थेषु वक्ष्यामः, उक्तः इत्यादि अवलोकयितुं शक्नुमः। अनेन अनुसन्धातुः किं फलितम् इति चेत् अनावश्यकविस्तारः ग्रन्थस्य परिहृतः भवति, ग्रन्थपरिमाणं च न्यूनीकृतं यावदपेक्षितं। नाम अस्माकं शास्त्रकाराः विवरणं न कुर्वन्तु इति वदन्ति, यतोहि अग्रे व्याख्यानम् इत्येव काचित् युक्तिः अस्ति। विवरणं विस्तारः प्रपञ्चः अवश्यमेव करणीयः, परन्तु कृतस्यैव पुनर्विवरणं न कर्तव्यं। तदर्थम् इदं युक्तिद्वयं सहकरोति। अवश्यमेव महद्ग्रन्थरचयित्रा सर्वेषु अपि शोधग्रन्थेषु तत्र आकारमहत्त्वं भवत्येव, न्यूनातिन्यूनं शताधिकपृष्ठानि भवन्त्येव, तत्र उक्तस्यैव पुनरुक्तिः न करणीया। तदर्थं युक्तिद्वयमिदम् उपयोक्तुं शक्यते। अन्यदपि अनेन तत्र शोधकर्ता नाम कुत्र कुत्र कः विचारः मया कथितः अस्ति इति स्वयं जानीयात्। कुत्र नाम पूर्वत्र किं कथितम्, अग्रे किं कथितं, वर्तमानप्रसङ्गे किमस्ति इत्यादि
स्वग्रन्थस्य विषये एव समीचीना गतिः, सम्यक् ज्ञानं, सम्यक् नियन्त्रणम् अस्ति चेत् एतां युक्तिं सम्यक् प्रयोक्तुं शक्नोति। स्वलिखितं स्वयमेव वाचयितुं यदि न शक्नोति तर्हि एतस्याः युक्तेः प्रयोजनं न भवति। तस्मात् समग्र स्वकीयग्रन्थे गतिरपि अपेक्षिता एतां युक्तिं प्रयोक्तुं। तेन स्वग्रन्थस्य, स्वेन निर्मितस्य ग्रन्थस्य सम्यक् स्मरणम्, अवबोधः एतद्युक्तिद्वयं स्थिरीकरोति। परीक्षकः अपि तत्र युक्तप्रयोगं लक्षयेत्। तन्नाम कुत्रचित् विवरणं प्रसक्तं, तत्र कथनापेक्षया इयं युक्तिः प्रयोक्तव्या, मम प्रौढिमा प्रदर्शनीया इति कारणेन कुत्रचित् सः अनपेक्षितस्थले प्रयोगं कृतवान् वा शोधकर्ता इत्यादि सर्वं परीक्षणीयं। यत्र प्रयुक्तं तद्युक्तिद्वयं तत्र प्रबन्धसौष्ठवं तेन रचितं वा, तेन रक्षितं वा इति ग्रन्थस्य सुसंहतत्वं अनेन साधितं वा इति एतद्युक्तिद्वय प्रयोगः यत्र लक्षितः तस्य मूल्यमापनं ग्रन्थपरीक्षकः, इवाल्युवेटर्, सः कर्तुं शक्नोति। इत्येवं चतस्रः युक्तयः, पूर्वपक्षः, उत्तरपक्षः, अतिक्रान्तावेक्षणम्, अनागतावेक्षणम् इति एताश्चतस्रः युक्तयः व्याख्यानेऽस्मिन् दृष्टाः।